येनाक्षरसमाम्नायमधिगम्य प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं नमस्कृत्य च वैयाकरणसिद्धान्तं। सप्तमी विभक्ति प्रकरणे इदानीं वयम् आयुक्तकुशलाभ्यां च सेवायाम् इति सूत्रपर्यन्तं दृष्टवन्तः। ततः अग्रे अग्रिमं सूत्रमस्ति यतश्च निर्धारणम् इति सूत्रमस्ति। यतश्च निर्धारणम् इति अत्रापि षष्ठी विभक्ति अनन्तरं सप्तमी विभक्ति च पर्यायेण विधीयते। षष्ठी सप्तम्यौ अत्र विषयः। पश्यामः सूत्रं यतः च निर्धारणम् इति त्रिपदं सूत्रम्। यतः च निर्धारणम् इति द्विपदं सूत्रम्। तत्र एवमस्ति, यतः इति अव्ययमस्ति, च इति अव्ययमस्ति, तदनन्तरं पुनः निर्धारणम् इति प्रथमान्तः शब्दः। यतः च अव्ययम् इति त्रिपदं सूत्रम्। यतः च निर्धारणम् इति त्रिपदं सूत्रम्। तत्र यदा निर्धारणं करोति इति तस्य आशयः एवमस्ति, कश्चन समूहः, तस्मात् समूहात् कस्यचित् एकस्य भागस्य पृथक्करणम् इति निर्धारणं। तस्य आशयः एवमस्ति। निर्धारणम् इत्युक्ते तत्र एवमस्ति, समुदायात् एकः समुदायः, तस्मात् समुदायात् एकदेशस्य, तस्य विशिष्य एकदेशस्य पृथक्करणम् इति तदस्ति निर्धारणम् इति तस्य अर्थः। निर्धारणम् इत्युच्यते। तदेव यदा तद् निर्धारणस्य किञ्चित् क्రైటీరియా भवति, पैरामीटर्स् भवन्ति। निर्धारणाय अत्र चत्वारः आधाराः दत्ताः सन्ति। तत्र आधारः भवति निर्धारणाय। केवलं यदा निर्धारणस्य कश्चित् मापनदण्डः भवति खलु, तर्हि तत्तु तत्र कश्चन आधारः भवति। तत्र जाति एक आधारः भवितुमर्हति, गुणः आधारः भवितुमर्हति, क्रिया आधारः भवितुमर्हति, संज्ञा आधारः भवितुमर्हति। जाति, गुण, क्रिया अनन्तरं संज्ञा इति एतेषाम् आधारेण एकस्मात् समुदायात् एकस्य भागस्य पृथक्करणं निर्धारणम् इत्यर्थः। निर्धारणम् इत्यस्य सः आशयः एवं पृथक्करणम् इति अस्ति। टेक्निकल समस्या जाता अस्ति। आम्, यन्त्रम् अहं कविकुलगुरु कालिदास संस्कृत विश्वविद्यालयं प्रति नीतवन्तः। अहं न जानामि तत्र किं जातं। बलेन तत्र गतवान् अहं। रेकार्डिङ्ग् चलति खलु? एवम् अस्तु, चिन्ता नास्ति। तत्र एवमस्ति, जाति, गुण, क्रिया अनन्तरं संज्ञा, एताभिः तदेव जाति गुण क्रियाभिः इति। अत्र संज्ञा इति नास्ति, सिद्धान्तकौमुद्यां संज्ञा इत्यपि अस्ति। जाति गुण क्रिया संज्ञाभिः समुदायात् एकदेशस्य पृथक्करणं निर्धारणं यतः ततः
षष्ठी सप्तम्यौ स्तः इति अस्ति। जाति गुण क्रिया सप्ज्ञाभिः समुदायात् एकदेशस्य पृथक्करणम् इति निर्धारणम्। यतः निर्धारणं भवति ततः षष्ठी सप्तम्यौ स्तः इति अर्थः। अर्थात् यः समुदायः भवति निर्धारणस्य तत् समुदायस्य षष्ठी विभक्तौ प्रयोगः भवति, अन्यथा सप्तमी विभक्तौ पर्यायेण प्रयोगः भवति। तस्मिन् विषये किञ्चित् वयं पश्यामः इतः। अत्र एक स्लैड् अस्ति, एकक्षणम्। एतदस्माभिः दृष्टम्, एतस्य अग्रिमः पश्यतु। अत्र कानिचन वाक्यानि सन्ति। प्राणिनां प्राणिषु मानवः श्रेष्ठः इति अस्ति। अत्र षष्ठी अस्ति, अत्र सप्तमी अस्ति। प्राणिनाम् इति षष्ठी, प्राणिषु इति सप्तमी। मानवः श्रेष्ठः। गवां गोषु कपिला बहुक्षीरा, अध्वकानाम् अध्वकेषु धावन् शीघ्रतमः, छात्राणां छात्रेषु रविः पटुः इति चत्वारि उदाहरणानि दत्तानि सन्ति। प्रथममस्ति जाति, द्वितीयमस्ति गुणः, जाति गुण, तृतीयमस्ति क्रिया, चतुर्थमस्ति संज्ञा। अत्र इति चतुर्णाम् एकैकम् उदाहरणम् अत्र दत्तमस्ति। तत्र पश्यतु, यतश्च निर्धारणम् इति सूत्रम्। जाति गुण क्रिया संज्ञाभिः समुदायात् एकदेशस्य पृथक्करणं तत्र निर्धारणं, ततः किं भवति इत्युक्तं षष्ठी सप्तम्यौ स्तः इति तस्य सूत्रस्य अर्थः। जात्या गुणेन क्रियया संज्ञया च समुदायात् एकदेशस्य पृथक्करणं निर्धारणम् इति उक्तं। ततः षष्ठी सप्तम्यौ स्तः इति तस्य अर्थः। तत्र पश्यतु, तस्य एवमस्ति, शब्दः चतुर्धा भवति। तत्र प्रथमः प्रकारः अस्ति शब्दस्य वृक्षः, गौः इत्यादि जातिवाचकाः भवन्ति। तद् द्रव्यमस्ति, जातिवाचकः वृक्षः गौः इत्यादि। द्वितीयः अस्ति गुणवाचकः शब्दः। यथा तत्र गुणः भवति, यथा शुक्लः कपिलः इत्यादि। तत्र शुक्लः कपिलः इत्यादि तत्र किं भवति, गुणाः भवन्ति। तदनन्तरं तृतीयः शब्दप्रकारः अस्ति क्रियावाचकः, यथा गच्छन् धावन् इत्यादि शब्दाः। चतुर्थः प्रकारः अस्ति संज्ञा, देवदत्तः चैत्रः च इत्यादि। तत्र एवं तत्र शब्दः चतुर्था, जातिवाचकः गुणवाचकः क्रियावाचकः संज्ञावाचकः च। कश्चित् समुदायः भवति, समुदायान्तर्गतः एकदेशः भवति। तत्र यथा 100 जनाः, 100 जनेषु 25 जनाः इति एकः भागः, 100 जनेषु 5 इति एकः भागः। एवं तत्र किं भवति, कश्चित् समुदायः, समुदायान्तर्गतः एकदेशः, स च एकदेशः। तस्य एकदेशस्य निर्धारणं कथं भवति, जाति गुणः क्रिया संज्ञा वा भवति। एतादृशस्य एकदेशस्य समुदायात् पृथक्करणं श्रेष्ठत्वादिधर्मं पुरस्कृत्य यथा विवक्षते, तत्रापि विशेषतया श्रेष्ठत्वादि धर्मं पुरस्कृत्य विवक्षते, तदा समुदायात् षष्ठी सप्तम्यौ स्तः, षष्ठी सप्तम्यौ भवतः इति सूत्रस्य अर्थः। तत्र पश्यतु, एतत् स्पष्टमस्ति। अर्थात् एकः समुदायः, तस्मात् एकदेशस्य निर्धारणं, तस्य आधारः जाति गुण क्रिया अथवा संज्ञा भवति। एवं तस्य निर्धारणं भवति। तत्र षष्ठी विभक्तिरपि भवति समुदायात्, अथवा सप्तमी विभक्तिरपि भवति इत्यर्थः। पश्यतु, अत्र एतत् उदाहरणं। प्राणिनां मानवः श्रेष्ठः इत्यत्र समुदायः प्राणिनः, तदेकदेशः मानवः, सर्वे प्राणिनः। तत्र मानवः एकदेशः, तस्य सर्वेषु प्राणिषु मानवः एकभागः, तत्र एकदेशः। तर्हि तत्र पश्यतु, तस्य पृथक्करणं
श्रेष्ठत्वेन धर्मेण विवक्षितः। सर्वेषु प्राणिषु मानवः श्रेष्ठः इति तत्र श्रेष्ठत्वं दर्शयति मानवस्य। तस्य पृथक्करणं श्रेष्ठत्वेन धर्मेण विवक्षितः। अतः प्राणिरूपसमुदायात् षष्ठी भवति। अत्र समुदायः किमस्ति? प्राणिसमुदायः। तस्मात् समुदायवाचकात् प्राणिशब्दात् अत्र किं भवति? षष्ठी विभक्ति भवति। तर्हि प्राणिनां मानवः श्रेष्ठः इति षष्ठी विभक्ति भवति। जात्या पृथक्करणस्य इदम् उदाहरणम् इति उक्तं। यदि सप्तमी भवति चेत् प्राणिषु मानवः श्रेष्ठः इति तत्र भवति। अत्र एकदेशभूतः मानवः मनुष्यत्वजातियुक्तः। जात्या पृथक्करणस्य उदाहरणमेतत्। अत्र एकदेशभूतः मानवः मनुष्यजातियुक्तः। जात्युपसर्जन व्यक्तिवाचकः इत्यर्थः। जात्युपसर्जन व्यक्तिवाचकः तत्र जाति इति तस्य विशेषणमस्ति, परन्तु मनुष्य इति व्यक्तिवाचकः शब्दः तत्र अस्ति। तर्हि तत्र पुनः किं भवति? तत्र षष्ट्यभावे सप्तमी भवति। प्राणिषु मानवः श्रेष्ठः इति तत्र सप्तमी भवति। सप्तमी भवति चेत् प्राणिषु मानवः श्रेष्ठः इति प्रयोगः भवति। अत्र उभयतापि भवति। प्राणिनां मानवः श्रेष्ठः इति षष्ट्यां प्रयोगः भवति। पर्यायेण सप्तमी भवति चेत् प्राणिषु मानवः श्रेष्ठः इत्यपि तत्र प्रयोगः भवति इति प्रथमं जात्याधारेण निर्धारणस्य इदम् उदाहरणं प्रथमम्। तदनन्तरं द्वितीयम् उदाहरणं पश्यामः गुणस्य। अत्र पश्यतु, गोसमुदायः। गवां कपिला बहुक्षीरा इति अस्ति। गवां कपिला बहुक्षीरा इति तत्र गवां गणः एकः समुदायः। तत्र कपिलवर्णयुक्ताः गावः भिन्नाः, एकदेशः। सर्वविधवर्णयुक्ताः गावः सन्ति। तासु कपिला इति एकवर्णविशेषः। इत्यत्र समुदायः गावः कपिला तस्याः पृथक्करणं बहुक्षीरत्वेन धर्मेण विवक्षितः। तत्र धर्मः किमस्ति? बहुक्षीरत्वम् अस्ति। अर्थात् कपिलवर्ण गवां तत्र किं भवति इति तत्र तेषां बहुक्षीरत्वम् अस्ति, बहु दुग्धं दास्यति इत्यर्थः। अतः गोरूपसमुदायः षष्ठी भवति। अत्र समुदायः अस्ति गवां समुदायः, तस्मात् समुदायात् षष्ठी विभक्ति भवति। तत्र गुणेन पृथक्करणस्य इदम् उदाहरणम्। अत्र गुणमाधारीकृत्य अत्र पृथक्करणं भवति। अत्र एकदेशभूता कपिला, अत्र एकदेशभूता कपिला कापल्यगुणयुक्ता। तत्र गुणः अस्ति। कः गुणः? कपिलता अथवा कापिल्यम् इति गुणः। तत्र कापिल्यगुणयुक्ता इति अस्ति। गुणोपसर्जन द्रव्यवाचिका। अत्र द्रव्यमस्ति गौ, तस्य गुणः अस्ति कपिलत्वं। तर्हि गुणोपसर्जन गुणविशिष्ट द्रव्यवाचिका इत्यर्थः। गुणविशिष्ट द्रव्यवाचिका इत्यर्थः। अनन्तरं पुनः किं भवति? तत्र षष्ट्यभावे सप्तमी विभक्ति भवति। तर्हि गोषु कपिला क्षीरा बहुक्षीरा इति तत्र सप्तमी विभक्तौ उदाहरणं भवति। तर्हि गवाम् इति षष्ठी, अत्र गोषु इति सप्तमी। गवां कपिला बहुक्षीरा, गोषु कपिला बहुक्षीरा इति तत्र भवति। पुनः तृतीयम् उदाहरणमस्ति क्रिया। क्रियया कथं भवति इति तृतीयम् उदाहरणम्। अध्वकानां धावन् शीघ्रतमः इति अस्ति। अध्वकानां धावन् शीघ्रतमः इति अग्रिमम् उदाहरणं। तत्र किमस्ति इति पश्यामः वयं। तत्र एवमस्ति, पश्यतु। तत्र अध्वकानां धावन् शीघ्रतमः इत्यत्र अध्वकाः अर्थात् अध्वे मार्गे ये गच्छन्ति ते अध्वकाः। ये मार्गे गच्छन्ति, मार्गे विहरन्ति, ते के भवन्ति? ते अध्वकाः भवन्ति। अध्वकाः इति एकः समुदायः। तदेकदेशः धावन् इति। अर्थात् तत्र बहवः जनाः मार्गेण गच्छन्ति। तेषु केचन धावन्ति।
अर्थात् ते शीघ्रतमः, धावन् शीघ्रतमः। यः एकः अत्र एकवचनमस्ति, धावन् शीघ्रतमः। तर्हि तत्र किमस्ति, अत्र क्रिया अस्ति। अध्वे अध्वा तत्र मार्गेण ये गच्छन्ति तत् क्रिया अस्ति। तत्र पुनः क्रियया एकदेशस्य पृथक्करणम् इति अर्थः। तत्र अध्वकाः इति समुदायः, तदेकदेशः धावन्, तस्य पृथक्करणं, पृथक्करणस्य धर्मः कः अत्र अस्ति, शीघ्रतमत्वम् इति। शीघ्रतमत्वम् अत्र धर्मः, पृथक्करणाय धर्मः अस्ति शीघ्रतमत्वम्। तर्हि शीघ्रतमत्वेन धर्मेण विवक्षितः, अतः अध्वकरूपसमुदायः षष्ठी भवति। अत्र समुदायः अध्वकानां समुदायः, तस्मात् षष्ठी भवति। क्रियया पृथक्करणस्य इदम् उदाहरणम्। अत्र क्रियाद्वारा इदं तत्र पृथक्करणम् अथवा निर्धारणम्। अत्र किमस्ति, एकदेशभूतः धावन् इति धावनक्रियायुक्तः, क्रियोपसर्जन द्रव्यवाचकः इति। अत्र द्रव्यवाचकत्वं तु अस्ति एव, यः गच्छति सः द्रव्यमेव अस्ति सः। तर्हि तत्र कीदृशः सः, क्रियोपसर्जन द्रव्यवाचकः, क्रियाविशिष्टः अस्ति, क्रियाविशिष्ट द्रव्यवाचकत्वं तत्र अस्ति इत्यर्थः। यदि तत्र तत्रापि एवं, तत्र एकवाक्यं न आगतमस्ति, तत्र एतदस्ति, यदि तत्र किं न भवति चेत्, षष्ठीविभक्ति नास्ति चेत् पर्यायेण तत्र किं भवति, अध्वकेषु धावन् शीघ्रतमः इति तत्र उदाहरणं भवति। तत्र सप्तमी विभक्तौ भवति। अग्रे तत्र पश्यतु, संज्ञाविषयः। छात्राणां रविः पटुः इति उदाहरणं। छात्राणां रविः पटुः इति उदाहरणमस्ति। इत्यत्र छात्राः समुदायः, छात्राणां महान् समुदायः, रविः तदेकदेशः। तत्र कश्चन एकः छात्रः अस्ति रविः। तर्हि अत्र पृथक्करणं किं भवति, नाम्ना भवति, संज्ञया भवति अत्र। अर्थात् सर्वे छात्राः, तेषु रवि इति एकसंज्ञया एकस्य पृथक्करणं क्रियते। तस्य पृथक्करणं पटुत्वेन धर्मेण विवक्षितः, पटुत्वेन धर्मेण विवक्षितः। अत्र छात्ररूपसमुदायः षष्ठी। अनन्तरं किं भवति, संज्ञया पृथक्करणस्य इदम् उदाहरणम्। एतत् सर्वं यथापूर्वम्। अत्र एकदेशभूतः रविः, रविरिति संज्ञायुक्तः, तत्र तस्य संज्ञा अस्ति रवि इति। संज्ञोपसर्जनद्रव्यवाचकः, तर्हि अत्र एवमस्ति, अत्र एकदेशभूतः रविरिति संज्ञायुक्तः, तत्र संज्ञोपसर्जनद्रव्यवाचकः एषः, संज्ञोपसर्जनद्रव्यवाचकः एषः इति अस्ति तत्र। अतः छात्ररूपसमुदायात् षष्ठी भवति इति। संज्ञया पृथक्करणस्य इदम् उदाहरणम् इति उक्तम्। अत्र एकदेशभूतः रविः, रविरिति संज्ञायुक्तः, संज्ञोपसर्जनद्रव्यवाचकः। अत्रापि किं भवति, यदा अत्र छात्रेषु इति भवति, यदि षष्ठी न भवति चेत् सप्तमी भवति, छात्रेषु इति सप्तमी प्रयोगः भवति। एवं तत्र जाति, गुण, क्रिया, संज्ञा इत्यादिभिः यद् समुदायात् एकदेशस्य पृथक्करणं निर्धारणं यतः भवति, ततः षष्ठी सप्तम्यौ स्तः इति अस्माभिः दृष्टं। तत्र एवमस्ति। एतेन इदानीं वयं किञ्चित् तत्र एतत् पश्यामः। इदानीम् अत्र अस्माकं पुस्तके किमस्ति इति पश्यामः। यतश्च निर्धारणम् इति तत्र सूत्रम्। एतत् सूत्रार्थः विवृतः। जाति, गुण, क्रिया, संज्ञाभिः समुदायात् एकदेशस्य पृथक्करणं निर्धारणं यतः ततः षष्ठी सप्तम्यौ स्तः इति उक्तम्। नृणां नृषु वा ब्राह्मणः श्रेष्ठः इति अत्र उदाहरणं। नृणां समुदायः, ब्राह्मणः इति एकदेशः। तर्हि नृणाम् इति शब्दः षष्ठी भवति अथवा सप्तमी भवति। गवां गोषु वा कृष्णा, तत्र कपिला इति आसीत्, अत्र कृष्णा इति अस्ति बहुक्षीरा। तत्र अध्वकानाम् उद्योगेषु इति
अत्र गच्छतां गच्छस्सु धावन् शीघ्रः इति उदाहरणं। छात्राणां छात्रेषु वा मैत्रः पटुः इति उदाहरणम्। एवं कानिचन उदाहरणानि अत्र दत्तानि सन्ति। अर्थात् पूर्वोक्त उदाहरणानि एव अत्रापि स्मर्तव्यानि, समानः एव विषयः, तत्र विशेषविवरणस्य आवश्यकता नास्ति। यदि एतेषाम् उदाहरणानां तत्र विवरणस्य आवश्यकता नास्ति इत्यर्थः। तर्हि आहत्य एतस्य सूत्रस्य विवरणम् अत्र समाप्तं। यतश्च निर्धारणम् इति तत्र सूत्रम्। अग्रे वयं गच्छामः। पञ्चमी विभक्ते इति अग्रिमं सूत्रम्। पञ्चमी विभक्ते इति सूत्रमस्ति। पञ्चमी विभक्ते इति द्विपदं सूत्रमस्ति। द्विपदं सूत्रमस्ति। पञ्चमी इति प्रथमान्तं, विभक्ते इति तत्र किं भवति, विभक्ते इति सप्तम्यन्तं भवति। यतश्च निर्धारणम् इति तत्र अनुवर्तते। यतश्च निर्धारणम् इति तत्र अनुवृत्तिः भवति। तत्र विभागः विभक्तं निर्धार्यमाणस्य यत्र भेदः इति तत्र अस्ति सूत्रार्थः। वयं किञ्चित् अष्टाध्यायी.com तः पश्यामः। पश्यतु, संकेतः अस्ति। तत्र पश्यतु, द्विपदं सूत्रं। पञ्चमी इति प्रथमा एकवचनं, विभक्ते इति सप्तमी एकवचनं। तत्र यतः इति अनुवर्तते, यतश्च निर्धारणम् इति सूत्रात्। तत्र पुनः किमस्ति, पञ्चमी इति अनुवर्तते। च इति पञ्चमी इति अस्ति, च इत्यनेन च पञ्चमी इति पञ्चमी इति सूत्रे अस्ति, विभक्ते इति अस्ति, तावदेव। तत्र सप्तमी इति आवश्यकं भवति। सप्तमी इति अनुवर्तते। तत्र सप्तम्यधिकरणे च इति सूत्रात् सप्तमी इति अनुवर्तते। एवं भवति। तर्हि पूर्वोक्तसूत्रस्य तत्र ईषद्मात्र अपवादसूत्रमस्ति एतत्। अर्थात् तत्र पूर्वम् उक्तं सूत्रमस्ति, तस्मिन्नेव विषये किञ्चित् विशेषतया तत्र नियमः अत्र विधीयते। तत्र अपवादः इति न, किञ्चित् विस्तारः इव अस्ति। एकैका दृष्ट्या अपवादः एव पश्यामः। तत्र पञ्चमी विभक्ति भवति। पञ्चमी विभक्ति भवति। तत्र किमस्ति, विभागः इति विभक्तम् इत्यर्थः। विभागो नाम विभक्तम् इत्यर्थः। तत्र विभक्तम् इति अर्थः। तस्य अर्थ आशयः एवमस्ति, अन्यस्मात् निर्धारणं करोति इत्यर्थः। यस्य अन्यस्मात् निर्धारणं करोति। अत्र वस्तुतः शब्दत्रयम् अस्माभिः द्रष्टव्यमस्ति। एकः शब्दः अस्ति निर्धार्यमाणः इति। एकः शब्दः अस्ति निर्धार्यमाणः। लिखित्वा स्थापयामि अत्र। तत्र तदा किञ्चित् सरलतया वयं द्रष्टुं शक्नुमः। प्रथमः शब्दः अस्ति निर्धार्यमाणः इति शब्दः। रैट्? शब्दः
निर्धार्यमाणः निर्धार्यमाणः इति एकः शब्दः इति एकः शब्दः भवति निर्धार्यमाणः राइट तदनन्तरं तर्हि निर्धार्यमाणः इत्युक्ते कः अर्थः यस्मात् यस्य निर्धारणं करोति तत् निर्धार्यमाणमस्ति यस्य निर्धारणं करोति अर्थात् निर्धार्यमाणम् अनन्तरं यस्मात् निर्धारणं करोति निर्धार्यमाणं नाम यस्य निर्धारणं भवति पुनः तत्र यस्मात् निर्धारणं भवति तस्य नामापि अस्ति वयं तस्यापि एकं नाम दद्मः निर्धार्यमाण अवधि निर्धारण अवधि इति वदामः किं वदामः निर्धारणावधि इति एकः शब्दः तर्हि निर्धारणावधि इति शब्दद्वयम् आगतम् निर्धार्यमाणः निर्धारणावधि यस्य निर्धारणं करोति यस्य पृथक्करणं करोति सः निर्धार्यमाणः यस्मात् पृथक् करोति सः निर्धारण अवधि इति शब्दद्वयम् तर्हि अनन्तरं तृतीयः नाम तृतीयः शब्दः अस्ति विभक्तम् इति अथवा विभागः इति एकः शब्दः इतोपि अस्ति तर्हि एवं तत्र शब्दत्रयम् अत्र आगतमस्ति निर्धार्यमाणः इति शब्दः निर्धारण अवधिः इति शब्दः अनन्तरं विभागः इति शब्दः तर्हि निर्धार्यमाणः इत्युक्ते यस्य निर्धारणं भवति पृथक्करणं भवति सः निर्धार्यमाणः यस्मात् पृथक्करणं भवति स निर्धारण अवधिः अनन्तरं निर्धारणम् इति कार्यम् अर्थात् विभागः इति तृतीयः विषयः तर्हि एवमेवमस्ति तत्र इदानीं तस्य आशयः किमस्ति विभागः विभक्तं निर्धार्यमाणस्य यत्र भेद एव तत्र पञ्चमी भवति पश्यतु पूर्वोक्त उदाहरणे पूर्व यदस्य निर्धारणम् इति सूत्रे एवमस्ति तत्र पश्यतु तत्र नृणाम् इति उदाहरणमासीत् तत्र कानिचन उदाहरणानि वयं दृष्टवन्तः कानि उदाहरणानि तत्र पश्यतु यदा प्राणिनां मानवः श्रेष्ठः प्राणी इति समुदायः मानवः अपि तत्र अन्तर्भवति तर्हि किं भवति मानवस्य प्राणिनः तत्र किं नास्ति पृथक् भेदः नास्ति अर्थात् तत्र तस्मिन्नेव समुदाये अस्ति सः अर्थात् तत्र किं नास्ति अंश अंशिभावः इति वदति तत्र अंशांशि सम्बन्धः अर्थात् अंशी इति प्राणी तस्य अंशः अस्ति किं मानवः तत्र तयोर्मध्ये भेदः नास्ति तयोर्मध्ये भेदः नास्ति इत्युक्ते भेदः नास्ति इत्युक्ते कीदृशः भेदः नास्ति तत् समानद्रव्यमस्ति समानमस्ति तत्र केवलम् अंश अंशि भेदः यदा यदा अत्र प्राणी अपि प्राणी समूहः मानवः अपि प्राणी अस्ति यदा गवां कपिला बहु क्षीरा तत्र कपिलापि गो अस्ति तर्हि तत्रापि अंशांशि सम्बन्धः अस्ति अत्र सर्वत्र यतश्च निर्धारणम् इत्यत्र सर्वत्र अंश अंशिभाव सम्बन्धः भवति अर्थात् पूर्वोक्त उदाहरणे तत्र विभक्त निर्धार्यमाण अनन्तरं निर्धारणावधि एतयोः द्वयोः मध्ये भेदः नास्ति एतयोर्द्वयोः मध्ये अंशांशिभावः भवति परन्तु अस्मिन् सूत्रे यद् भवति तत्र अंशांशिभावः नास्ति पूर्णरूपेण पृथक् भवति तादृशनिर्धारणं करोति तत्र केनापि वैशिष्ट्येन वा केनापि कारणेन तत्र करोति तत्र पञ्चमी विभक्ति भवति इत्यर्थः अर्थात् किमस्ति निर्धार्यमाणस्य निर्धारण अवधि एतयोः द्वयोः मध्ये भेदः एव भवति अर्थात् समानं न तत्र पश्यतु उदाहरणतः किञ्चित् इतोपि स्पष्टं भवति माथुराः पाटलीपुत्रकेभ्यः आढ्यतराः इति उदाहरणं तत्र दत्तमस्ति माथुराः पाटलीपुत्रकेभ्यः आढ्यतराः इति अस्ति पश्यतु अत्र माथुराः भिन्नाः पाटलीपुत्रकाः भिन्नाः
तयोर्मध्ये कोऽपि सम्बन्धः नास्ति, तत्र अंशांशिभावः नास्ति, तयोः मध्ये भेदः एव। तदेव विभागः विभक्तं निर्धार्यमाणस्य यत्र भेद एव तत्र पञ्चमी स्यात्। अत्र किमस्ति, अत्र माथुराः पाटलीपुत्रकेभ्यः आढ्यतराः इति। अत्र एवमस्ति, यत्र मथुरानिवासी जनाः कीदृशाः, पाटलीपुत्रकनिवासिभ्यः अधिकधनिनः सन्ति इति वाक्यस्य अर्थः। मथुरदेशनिवासिनः पाटलीपुत्रनिवासिभ्यः धनिनः अधिकधनिनः इति तत्र अर्थः। तर्हि अत्र माथुराः इति पृथक् अस्ति, पाटलीपुत्रकाः इति पृथक् अस्ति। तयोर्द्वयोर्मध्ये भेदः अस्ति। माथुराणाम् एकदेशः पाटलीपुत्रः न, माथुराणाम् एकदेशः अथवा माथुरेषु एकदेशः पाटलीपुत्रकाः न, तयोर्मध्ये भेदः अस्ति। यदि तादृशभेदः यत्र भवति तत्र निर्धारणं भवति, तर्हि तत्र निर्धारणावधिवाचकशब्दात् पञ्चमी विभक्ति भवति। निर्धारणवाचकशब्दात् अत्र पश्यतु, इदानीं निर्धार्यमाणः, निर्धार्यमाणः कः भवति, अत्र निर्धार्यमाणः कः अस्ति, निर्धार्यमाणाः भवन्ति माथुराः। निर्धारण अवधि किमस्ति, पाटलीपुत्रकाः, पाटलीपुत्रकाः इति तत्र किं भवति, निर्धारण अवधि भवति, रैट्। निर्धार्यमाणः निर्धार्यमाणः अस्ति माथुराः, निर्धारणावधि पाटलीपुत्रकाः। तर्हि किं भवति, विभागः अस्ति, अत्र भेदः अस्ति, अत्र भेदः अस्ति, विभागः अस्ति। कीदृशभेदं दर्शयति, आढ्यतराः इति तत्र दर्शयति। तत्र एतद् वस्तुतः एवं तत्र दर्शयितुं, किं दर्शयितुम्, एवम् एतादृशं निर्धारणं दर्शयितुं वस्तुतः प्रत्ययद्वयम् उपयुज्यते सामान्यतः। तत्र एकः प्रत्ययः अस्ति, कः, तरप् इति प्रत्ययः अस्ति। द्वितीयः प्रत्ययः अस्ति, कः प्रत्ययः भवति, इयसुन् इति प्रत्ययः भवति। इति एतैः प्रत्ययैः एतद् दर्शयितुं शक्यते। अर्थात् एवं किं वदामः, एतद् भेदं दर्शयितुं तत्र एतत् तत्र इयसुन् प्रत्ययः अनन्तरम् अथवा तरप्रत्ययः, एतद्वारा एतस्य निर्धारणं अत्र तु तरप्रत्ययः अस्ति। पाटलीपुत्रके, अत्र माथुराः पाटलीपुत्रकेभ्यः आढ्यतराः इति तरप्रत्ययः अत्र दत्तः अस्ति। तरप्रत्ययम् उपयुज्य अत्र भेदं दर्शयति। तर्हि पश्यतु, अत्र माथुराः पाटलीपुत्रकेभ्यः आढ्यतराः इत्यत्र तत्र कथं विभागः भेदः निरूपणं करोति, माथुरः निर्धार्यमाणः, पाटलीपुत्रकः निर्धारणावधि। तर्हि अत्र द्वौ अपि भिन्नौ, भेदः अस्त्येव, न तु माथुराणाम् एकदेशः पाटलीपुत्रकाः अथवा पाटलीपुत्रकस्य अंशः अपि नास्ति माथुराः, तयोर्मध्ये भेदः अस्ति। तस्मात् तत्र किं भवति, द्वयोः मध्ये भिन्नभिन्नता अस्ति, इत्युक्ते अंशांशिभावः नास्ति। अंशांशिभावः अत्र नास्ति। अंशांशिभावः नास्ति इति कृत्वा तत्र किं भवति, पञ्चमी विभक्ते इति सूत्रेण निर्धारणावधि पाटलीपुत्रकशब्दात् पञ्चमी विभक्ति भवति। पाटलीपुत्रकेभ्यः इति प्रयोगः भवति, पाटलीपुत्रकेभ्यः इति वाक्यं भवति। तत्र एवं पाटलीपुत्रकेभ्यः आढ्यतराः इति माथुराः इति तत्र भवति। तत्र सामान्यतः एतत् दर्शयितुं तरप्रत्ययः अथवा इयसुन् प्रत्ययः भवति। यदा कुत्रचित् एवमपि भवति, अर्थवशात् अपि स्वीकरणीयं भवति। सर्वत्र एवं तत्र दर्शयितुं प्रत्ययः अपेक्षितः इति तु नास्ति, कुत्रचित् तद् विनापि भवति। तत्र पश्यतु, यदा एतद् उदाहरणमस्ति एकं, वज्रादपि कठोराणि इति उदाहरणमस्ति। तत्र पश्यतु, वज्रादपि कठोराणि इति प्रयोगः। वज्रादपि कठोराणि इति एकमस्ति वाक्यं।
तत्र पश्यतु अत्र तत्र किमपि नास्ति। वज्रादपि कठोराणि इत्यत्र किं नास्ति, तत्र इयसुन् प्रत्ययः वा तरप्रत्ययान्तशब्दः तत्र नास्ति, परन्तु तत्र भेदः दृश्यते, भेदः दृश्यते। तत्र अत्र किं भवति, तत्र वज्रादपि कठोराणि इति, तत्र कठोराणि वज्रात् इति, कठोराणि इति निर्धार्यमाणः यदा मनः इति वा किमपि भवितुमर्हति, मनांसि वज्रादपि कठोराणि मनांसि कस्यचित् यदा एवं भवति, तत्र वज्रादिति तत्र निर्धारणावधि भवति। तत्र पश्यतु वज्रादपि कठोराणि इत्यत्र पञ्चमी विभक्ति भवति, परन्तु तत्र किं नास्ति, तत्र तरप्रत्ययान्तशब्दः वा एतत् नास्ति, अर्थात् एतदेव अनिवार्यं किमपि नास्ति। अर्थयुक्तः भवति चेदपि अर्थवशात् एतयोः द्वयोः यदि अत्र एतयोः द्वयोः प्रत्यययोः अर्थः गम्यमानः अस्ति, अत्र वस्तुतः साक्षात् प्रयोगः अत्र नास्ति, गम्यमानप्रयोगः अस्ति, तस्मात् अत्र नास्ति इति तत्र एतस्य विवरणमस्ति। एतदेव पञ्चमी विभक्ते इति, विभागः विभक्तं, तत्र फुल् स्टाप् अस्ति, अत्र मुद्रणे न दृश्यते, माथुराः इत्यत्रापि मुद्रणदोषः अस्ति। तर्हि अत्र एतस्य उदाहरणम्, एतस्य विवरणं दत्तमस्ति। अवधित्वं पञ्चमी विभक्ते, विभागः विभक्तमिति भावेत्तप्रत्ययाश्रयणात् इति भावः, यतश्च निर्धारणमिति अनुवर्तते। निर्धारणावधिभूतानां मनुष्यानां निर्धार्यमाणानां द्विजादीनां च सामान्यात्मना अभेदो विशेषात्मना भेदश्च स्थितः। तदेव अहम् उक्तवान् अंशांशिभावसम्बन्धः इति। तत्र कथमस्ति, तत्र एतयोर्द्वयोर्मध्ये निर्धार्यमाणानां निर्धारण अवधिभूतानां मनुष्याणां निर्धार्यमाणानां द्विजादीनां च सामान्यात्मना अभेदः विशेषात्मना भेदश्च दृश्यते। सामान्यतः अभेदः तत्र, सामान्यतः अभेदः तत्र किं, द्विजः अपि मानवः, मानवः अपि मानवः, तत्र किमस्ति, सामान्यतः अभेदः, विशेषतया भेदः। विशेषतया कः भेदः, तत्र मनुष्यः इति एकसमुदायः, द्विजः इति अपरसमुदायः। तत्र कथं, तत्र काल्पनिकम् अस्ति, तत्र किमस्ति, विशेषात्मना भेदश्च। एवं च निर्धारणे सर्वत्र कथंचित् भेदस्य सत्त्वात् विभक्त इत्यनेन भेद एव इत्यर्थः विवक्षितः। ततश्च यत्र निर्धारणावधेः निर्धार्यमाणस्य च भेद एव, न तु केनचित् केनापि उपात्तरूपेण भेदः, तत्रैव अस्य प्रवृत्तिः निर्धार्यमाणस्य। अर्थात् यत्र भेदः एव भवति तत्रैव अस्य सूत्रस्य प्रवृत्तिः भवति, यत्र अभेदः भवति तत्र तु एतस्य सूत्रस्य प्रवृत्तिः न भवति। पश्यतु, मथुरादेशीयाः पाटलीपुत्रकदेशीयापेक्षया अतिशयेन आढ्याः इत्यर्थः। अत्र पश्यतु, अत्र मथुरादेशीयत्व पाटलीपुत्रकदेशीयत्वयोः गोत्व अश्वत्ववद् विरोधात्, अत्र एतयोः द्वयोः महान् भेदः। कथं, तत्र आचार्यः एकम् उदाहरणेन स्पष्टयति, गोत्व अश्वत्ववत्, अर्थात् गौ अनन्तरम् अश्व इव भेदः, अत्र परस्परसम्बन्धः एव नास्ति। पाटलीपुत्रकाः भिन्नाः, माथुराः भिन्नाः इति कथञ्चिदपि तद्रूपेण न अभेद इति निर्धारणावधेः पञ्चमी इति भावः इति तस्य बालमनोरमा इति तावदेव एतस्य विवरणमस्ति। तथा इदं सूत्रं तत्र समाप्तं भवति। किं सूत्रं, पञ्चमी विभक्ते इति सूत्रम् इदानीं तत्र समाप्तं भवति। तदनन्तरं पुनः वयम् अग्रे गच्छामः। अग्रिमं सूत्रमस्ति साधु निपुणाभ्याम् अर्चायाम् अप्रतेः इति, अग्रिमं सप्तम्यप्रतेः इति। साधु निपुणाभ्याम् अर्चायाम् अप्रतेः इति त्रिपदं सूत्रमस्ति। तत् त्रिपदं सूत्रमिदम्। अत्र साधु निपुणाभ्याम् इति प्रथमं पदं, साधुश्च निपुणश्च तयोः इतरेतरयोगद्वन्द्वः साधु निपुणौ इति अस्ति। साधुश्च निपुणश्च तयोः इतरेतरयोगद्वन्द्वः साधु निपुणौ, ताभ्यां साधु निपुणाभ्याम्। अनन्तरं पुनः किमस्ति, अर्चायाम् इति शब्दः, सप्तमी इति शब्दः, अप्रतेः इति शब्दः।
न प्रतिः अप्रतिः तस्य अप्रतेः इति तस्य विग्रहवाक्यम्। न प्रतिः अप्रतिः तस्य अप्रतेः साधु निपुणाभ्याम् इति तृतीयान्तम् अर्चायाम् इति सप्तम्यन्तं तत्र सप्तमी इति प्रथमान्तम् अप्रतेः इति षष्ठ्यन्तम् एवं तत्र विवरणम् अस्ति तस्य। तर्हि तत्र एतत् सामान्यविषयः, दीर्घं सूत्रमस्ति चेत् विषयः तु अर्चायाम् इत्युक्ते सत्कारः, सम्माननं, पूजा इत्यादि अर्थेषु गम्यमानेषु इत्यर्थः। अर्चायाम् इत्युक्ते सत्कार, सम्मान, पूजादि अर्थे गम्यमाने इति तस्य आशयः। तत्र एतत् अत्रापि पश्यामः एकवारं। एतस्य विवरणं कृतमस्ति, तत्र पुनः दर्शनस्य आवश्यकता नास्ति। पश्यतु, अत्र अभ्यां योगे साधु निपुणाभ्यां योगे तत्र किमस्ति? सप्तमी स्यात् अर्चायाम् इति अस्ति। अर्थात् एवमस्ति, न तु प्रतेः प्रयोगे, प्रतिशब्दस्य प्रयोगे अयं नियमः न भवति। इदानीं पश्यतु, अत्र दत्तं स्यात्, तत्र एवमस्ति साधु निपुणाभ्याम् इति। तत्र साधु इत्युक्ते हितकारी इत्यर्थः। तत्र आभ्यां योगे सप्तमी स्यात् अर्चायां न तु प्रतेः इति अस्ति। तत्र एषः विषयः अस्ति। इदानीम् एतस्य सूत्रस्य एकः विषयः अस्ति चिन्तनीयः। साधुशब्दस्य प्रयोगे पूजा इत्यादिषु अर्थेषु साधुशब्दस्य प्रयोगे योगे सप्तमी विभक्ति भवति इति उक्तं। तस्य उदाहरणं किं दत्तमस्ति? मातरि साधुः निपुणः वा इति। इदमेव उदाहरणं वयं पूर्वमपि दृष्टवन्तः खलु। साध्वसाधुप्रयोगे किं भवति इति। साध्वसाधुप्रयोगे च इति तत्र एकं वार्तिकं वयं पठितवन्तः, भवन्तः स्मरन्ति। तत् गतदिवसे वयं पठितवन्तः। किमासीत् तत्र? साध्वसाधुप्रयोगे अर्हाणां कर्तृत्वात् पूर्वम् आगतं खलु। कुत्र आगतं तत्? साध्वसाधुप्रयोगे च सप्तम्यधिकरणे इति सूत्रस्य सन्दर्भे वयं दृष्टवन्तः। साध्वसाधुप्रयोगे च। तर्हि साधुशब्दस्य प्रयोगे सप्तमी भवति इति पूर्वमेव उक्तमस्ति चेत् पुनः इदानीम् अत्र साधुनिपुणाभ्याम् अर्चायाम् इत्यस्य का आवश्यकता अस्ति इति एकः प्रश्नः अस्ति। तर्हि तत् वस्तुतः किमस्ति? तत्र साधुसाधुप्रयोगे इति यत्र प्रयोगः कृत्वा पुनः अत्र पुनः दृश्यते, तत्र एतस्य तत्र वस्तुतः आशयः एवं भवति। एकया दृष्ट्या वस्तुतः नियमः इव दृश्यते एषः। अत्र सूत्रकारः वदति सूत्रकारस्य साधुनिपुणाभ्यां तृतीया इति अस्ति। तर्हि अत्र आशयः एवमस्ति, तत्र साधुशब्दस्य योगे सप्तमी भवति। तत्र किमस्ति? साधुसाधुयोगे तत्र नियमः किं क्रियते? साधुशब्दस्य योगे सप्तमी भवति चेत् तत्र प्रतिशब्दस्य योगः न भवति, तत्रैव भवति इत्याशयः। साधुशब्देन सह योगे सप्तमी भवति चेत् तत् कुत्र भवति? यत्र प्रतिशब्दस्य योगः न भवति तत्रैव इति नियमः क्रियते। अत्र सिद्धे सत्य आरम्भः नियमः। तत्र वस्तुतः वार्तिकमस्ति तत्, तथापि एवं विवरणं दृश्यते कुत्रचित् इति मम कथनस्य आशयः। वस्तुतः साध्वसाधुप्रयोगे च इति वार्तिकमस्ति, सूत्रोत्तरमस्ति वार्तिकं। सूत्रमेव प्रथमम् आगतमस्ति साधु इति, परन्तु तस्य आशयः एवमस्ति। पुनः अपि वार्तिककारः तत्र एतत् स्वीकृतवान्, तस्य कदाचित् एवम् आशयः स्यात् इति कुत्रचित् व्याख्यानेषु दृश्यते। अन्यथा तस्य आवश्यकता नास्ति। कारणं तत्र किमस्ति? साधुशब्दस्य योगे सप्तमी भवति इति तु अत्र सूत्रेणैव भवति। तत्र मातरि साधु इत्यस्य निष्पत्तिः भवति, पुनः साध्वसाधुप्रयोगे च इति किमर्थम् इति प्रश्नः अस्ति। तस्य एतादृशं किमपि वक्तव्यं भवति तत्र। अस्तु, अर्चायां किम् इति अस्ति प्रश्नः। अर्चायां किम् इति प्रश्नः अस्ति। तस्य उत्तरम् उक्तं निपुणः राज्ञः भृत्यः इति अस्ति। तत्र आशीर्वादार्थः नास्ति।
अर्चार्थः पूजार्थः नास्ति, तत्र केवलं स्टेट्मेण्ट् अस्ति। निपुणः राज्ञः भृत्यः इति, अर्थात् राज्ञः भृत्यः निपुणः अस्ति। तत्र किमस्ति, तत्र तत्र अर्चा इति अर्थः नास्ति, पूजा वा सम्माननं वा तादृशं किमपि नास्ति, केवलम् एकं स्टेट्मेण्ट् अस्ति। तत्र एवं सप्तमी विभक्ति न भवति। निपुणः इति राज्ञी निपुणः इति प्रयोगः न भवति, राज्ञः भृत्यः निपुणः इति प्रयोगः। अन्यथा भृत्यः राज्ञी निपुणः इति प्रयोगः भवति चेत् तस्य अर्थः एव भिन्नः भवति। तत्र अत्र एवं नास्ति। अत्र किं भवति, अत्र एवमस्ति, केवलं निपुणः अस्ति, राज्ञः भृत्यः निपुणः अस्ति। इह तत्त्वकथने तात्पर्यम् इति उक्तं। तत्त्वकथनं केवलम् उद्दिष्टमस्ति। तत्त्वकथनं नाम सामान्य स्टेट्मेण्ट्। तत्त्वकथनस्य आशयः एवमस्ति। तत्त्वकथनम् इत्युक्ते सिम्पल् स्टेट्मेण्ट् इत्यर्थः। केवलम् एक राज्ञः सेवकः निपुणः इति एकं स्टेट्मेण्ट् अस्ति। अत्र तस्य बहु पूजा इत्यादिकं किमपि नास्ति। अप्रत्यादिभिरिति वक्तव्यम् इति केचन वदन्ति। तत्र किमस्ति, लक्षणेत्थम्भूताख्यान इति तत्र प्रतिपरि अनवः इति अस्ति। प्रति परि अनु इति भवति। अत्र केवलं प्रति इति अत्र आगतमस्ति, प्रति अप्रतेः इति। वार्तिककारस्य मतमस्ति केवलं प्रतिशब्दस्य योगे अयं निषेधः न भवति, प्रति परि अनु एतेषां सर्वेषामपि योगे तत्र किं न भवति इति वक्तव्यं, सप्तमी विभक्ति न भवति इति वक्तव्यं। तस्मादेव तत्र पश्यतु, साधुः निपुणः वा मातरं प्रति, तत्र द्वितीया भवति। तत्र कर्मप्रवचनीय द्वितीया भवति। लक्षणेत्थम्भूताख्यानभागवीप्सासु प्रतिपर्यनवः इति तत्र कर्मप्रवचनीयसंज्ञा, तस्मात् ततः पुनः द्वितीया विभक्ति कर्मप्रवचनीये। तत्र एवमस्ति, तत्र मातरं प्रति साधुः, मातरं प्रति निपुणः इति एकं तत्र एवं प्रयोगः। मातरं परि साधुः, मातरं परि निपुणः इति द्वितीयं। मातरं अनु साधु, मातरम् अनु तत्र किं एतद् भवति इति तृतीयं। तत्र एवम् उदाहरणानि दत्तानि सन्ति। तावदेव एतस्य विवरणमस्ति। उपपदविभक्तिविषयः अस्ति साधु निपुणाभ्याम् अर्चायाम् अप्रतेः इति तत्र वार्तिकमस्ति। अप्रत्यादिभिरिति वक्तव्यम् इति। तस्य उदाहरणं साधुः निपुणः वा मातरं प्रति परि अनु वा इति अस्ति। अग्रिमं सूत्रमस्ति प्रसितोत्सुकाभ्यां तृतीया च इति अग्रिमं सूत्रं। प्रसितोत्सुकाभ्यां तृतीया च। प्रसित इति शब्दः, प्रसितश्च उत्सुकश्च, तयोः इतरेतरयोगद्वन्द्वः प्रसितोत्सुकौ इति। ताभ्यां प्रसितोत्सुकाभ्यां, प्रसितोत्सुकाभ्याम् इति तत्र अव्ययं। तत्र पुनः तृतीया च, तृतीया इति अव्ययं भवति। तत्र साधु निपुणाभ्याम् अर्चायां सप्तम्यप्रतेः इति सूत्रात् सप्तमी इति अनुवर्तते। एतत् सूत्रमस्ति। प्रसितोत्सुकाभ्याम् इति एकं पदं, तृतीया द्विवचनं, तत्र तृतीया इति प्रथमा एकवचनं, च इति अव्ययं। तत्र एवम् एतदपि प्रसितशब्दः उत्सुकशब्दः, एतयोः योगे इत्यर्थः। प्रसितः उत्सुकः इति, प्रसितः उत्सुकः, एतयोः द्वयोः शब्दयोः योगे तृतीया विभक्ति अपि भवति, सप्तमी विभक्ति अपि पर्यायेण भवति इत्यर्थः, विकल्पेन भवति इत्यर्थः। प्रसितस्य अर्थः अस्ति किमस्ति, प्रसितस्य अर्थः अस्ति आसक्तः, उत्सुकस्य अर्थः अस्ति उद्यतः इति अर्थद्वयं। किमस्ति, प्रसितस्य अर्थः आसक्तः, उत्सुकस्य अर्थः उद्युतः इति अस्ति। तत्र एतयोः द्वयोः साहचर्यादत्र तत्परः इत्यर्थः स्वीकरणीयः। प्रसिद्धशब्दस्य उत्सुकशब्दयोः च द्वयोः शब्दयोः तत्र कः अर्थः स्वीकरणीयः, तत्परः इत्यर्थः स्वीकरणीयः। तत्र पश्यतु, तत्परे प्रसितासक्त विशिष्टार्थोद्युक्त उत्सुकः इत्यमरः इति तत्र अस्ति। तत्पर इत्यर्थे यद् स्वीकरणीयम्।
तत्र वैषयिकाधिकरणत्वे सप्तम्यामेव प्राप्तायाम् इदं वचनम् इति अस्ति। तत्र आभ्यां योगे, आभ्याम् इति प्रसिद्धशब्दस्य योगे उत्सुकशब्दस्य योगे च तत्र तृतीया भवति, तृतीया भवति इत्यर्थः। तृतीया च, तत्र तृतीया अपि भवति, सप्तमी अपि भवति। तत्र उदाहरणं प्रसितः हरिणा हरौ वा, हरौ प्रसिता, हरौ तत्परः इत्यर्थः। हरिणा प्रसितः इति तस्मिन्नेव अर्थे। हरिणा उत्सुकः, हरौ उत्सुकः, उत्सुकौ उत्सुको हरिणा प्रसितो हरिणा हरौ वा इति तत्र उदाहरणचतुष्टयं। तत्र प्रसितः हरिणा इति एकं वाक्यं, प्रसितः हरौ इति द्वितीयं वाक्यं, उत्सुकः हरिणा इति तृतीयं वाक्यं, उत्सुकः हरौ इति चतुर्थं वाक्यम्। एवं चत्वारि उदाहरणानि अपि तत्र दत्तानि सन्ति। एवं प्रसितोत्सुकाभ्यां तृतीया च इति तत्र इदं सूत्रम्। एतेन सूत्रेण सह वयम् अद्य अत्र तिष्ठामः। इदानीं शान्तिमन्त्रेण अलङ्कुर्मः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः। धन्यवादः।